అష్టోత్తర శతనామ స్తోత్రం పఠిస్తున్న వారు బాలసుబ్రమణ్యం కలవలపల్లి గణేశో విఘ్నరాజ్చ లంబోదరో వక్రతుండో వికటో गणनायकः गजास्यः सिद्धिदाता च खर्वो मोषकवाहनः मोषको गणराजश्च शैलजानन्ददायकः गुहाग्रजो महातेजाः कुब्जो भक्तप्रियः प्रभुः सिन्धुराभो गणाध्यक्षः त्रिनेत्रो धनदायकः वामनः शूर्पकर्णश्च धूम्रः शङ्करनन्दनः सर्वार्थनाशको विघ्नः कपिलो मोदकप्रियः सङ्कष्टनाशनो देवः सुरासुरनमस्कृतः उमासुतः कृपालुश्च सर्वज्ञः प्रियदर्शनः हे रम्भो रक्तनेत्रस्य स्थूलमूर्तिः प्रतापवान् सुखदः कार्यकर्ता च बुद्धिदोक् व्याधिनाशकः इक्षुदण्डप्रियः सूरः क्षमायुक्तोऽघनाशकः एकदन्तो महोदारः सर्वदा गजर गजकर्षकः विनायको जगत्पूज दो दीन वत्सल विद्यादो महोत्साह दुखदौर्भाग्यनाशक मिष्टप्रियो फालचन्द्रो नित्यसौभाग्यवर्धनः दानपूरार्द्रगण्डश्च अंशको विभुतप्रियः रक्ताम्बरधरः श्रेष्ठः सुभगो नागभूषणः शत्रुध्वंसी चतुर्बाहुः सौम्यो दारिद्र्यनाशकः आदिपूज्यो दयाशीलो रक्तमुण्डो महोदयः सर्वगः सौख्यकृत्सुद्धः सौख्यकृत्सुद्धः कुछ कृत्यपूज्यो बुधप्रियः सर्वदेवमयः शान्तो भुक्तिमुक्तिप्रदायकः विद्यावान्तानशीलस्य वेदविन्मन्त्रविद् सुधी अभिज्ञातगतिर्ज्ञानी ज्ञानिगम्यो मुनिस्तुतः योगज्ञो योगपूज्यश्च फालनेत्रः शिवात्मजः सर्वमन्त्रमयः श्रीमान् अवसो वसकारकः विघ्नद्वंसी सदा हृष्टो भक्तानां फलदायकः स्तोत्रं गणेशस्य पठे च सादरं नरः तस्य वाञ्छितकामस्य सिद्धिर्भवति निश्चितम् इति श्रीवरदगणेश अष्टोत्तरशतनामस्तोत्रम्